శ్రీరామ అష్టోత్తర శతనామ స్తోత్రం. శ్రీరామో రామభద్రశ్చ రామచంద్రశ్చ శాశ్వతః రాజీవలోచన శ్రీమాన్ రాజేంద్రో రఘుపుంగవః जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः वालिप्रमथनो वाङ्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसलेयः खरध्वंसी विराधवदपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पा दलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजः दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमत्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्यशापशमन पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रुक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरद सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदार सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफल स्मृतसर्वाघनासनः आदिपुरुषः परमपुरुषो महापुरुष एव च पुण्योदयो दयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुष्यचारित्रो महादेवादिपूजितः सेतुकृज्जितवारासि सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः सूरः पीतवासाधनुर्धरः सर्वयज्ञाधिपो यज्ञ जरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानंद विग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः। एवं श्रीरामचन्द्रस्य नाम्नाष्टोत्तरं शतम् इति శ్రీరామాష్టోత్తరశతనామస్తోత్రం సంపూర్ణం। ఈ వీడియో ఇన్ఫర్మేటివ్ గా అనిపిస్తే ఇలాంటి మరిన్ని వీడియోస్ కోసం సింపుల్ స్తోత్రాన్ని సబ్స్క్రైబ్ చేయండి। లైక్, షేర్, సబ్స్క్రైబ్ చేయడం ద్వారా మన ఛానల్ని సపోర్ట్ చేయండి। మీ సపోర్ట్ మాకెంతో అవసరం। ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్। థ్యాంక్ యూ ఫర్ వాచింగ్।